मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं लक्ष्मणभ्राता मङ्गलं जानकीवरः मङ्गलं सुन्दरो रामो मङ्गलं हनुमत्प्रियः मङ्गलं परमानन्दो मङ्गलं परमेश्वरः मङ्गलं श्रीपद्मनाभो मङ्गलं पद्मलोचनः मङ्गलं करुणासिन्धुः मङ्गलं विश्वपालकः मङ्गलं सच्चिदानन्दो मङ्गलं जगदीश्वरः मङ्गलं श्रीरङ्गनाथो मङ्गलं पुरुषोत्तमः मङ्गलं कमलाकान्तो मङ्गलं भक्तवत्सलः मङ्गलं कमलानन्दो मङ्गलं कमलालयः मङ्गलं भगवान् कृष्णो मङ्गलं विश्वजीवनः मङ्गलं माधवो धीरो मङ्गलं धरणीधरः मङ्गलं देवकी पुत्रो मङ्गलं पुष्टिवर्धनः मङ्गलं रघुनामानो मङ्गलं बन्धुबान्धवः मङ्गलं रुक्मिणीनाथो मङ्गलं सुभति प्रियः मङ्गलं गोकुलाधीशो मङ्गलं देवकीसुता मङ्गलं लोकसारङ्गी मङ्गलं धर्मवर्धनः मङ्गलं सर्वशास्त्रज्ञो मङ्गलं साधुवल्लभः। इदं स्तोत्रं महादिव्यं महामङ्गलकारकं व्यासेन कथितं पूर्वं महापातकनाशनं यः पठेत् प्रातः उत्थाय सायंकालं नरोत्तमः कथनं परमैश्वर्यं लभते नात्र संशयः भवेद्वर्ष शतायुश्च सर्वरोगविवर्जितः मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति।